अथ पंचदशोऽध्यायः। मैत्रेय उवाच अथ तस्य पुनर्विप्रैरपुत्रस्य महीपतेः बाहुभ्यां मध्यमानाभ्यां मिथुनं समपद्यत। तद्दृष्ट्वा मिथुनं जातं ऋषयो ब्रह्मवादिनः ऊचुः परमसन्तुष्टा विदित्वा भगवत्कलां। ऋषय ऊचुः एष विष्णोर्भगवतः कला भुवनपालिनी इयं च लक्ष्म्याः सम्भूतिः पुरुषस्यानपायिनी। अत्र तु प्रथमो राज्ञां पुमान् प्रथयिता यशः पृथुर्नाम महाराजो भविष्यति पृथुश्रवाः। इयं च सुदती देवी गुणभूषणभूषणा अर्चिर्नाम वरारोहा पृथुमेवावरुन्धति। एष साक्षाद्धरेरंशो जातो लोकरिरक्षया इयं च तत्परा हि श्रीरनुजग्नेन पायिनी। मैत्रेय उवाच प्रशंसन्ति स्म तं विप्रा गन्धर्वप्रवरा जगुः मुमुचुः सुमनोधाराः सिद्धा नृत्यन्ति स्वस्त्रियः। शङ्खतुर्यमृदङ्गाद्या नेदुर्दुन्दुभयो दिवि तत्र सर्व उपाजग्मुर्देवर्षि पितॄणां गणाः। ब्रह्मा जगद्गुरुर्देवैः सहाश्रुत्य सुरेश्वरैः वैन्यस्य दक्षिणे हस्ते दृष्ट्वा चिह्नं गदाभृतः पादयोररविन्दं च तं वै मेने हरेः कलां यस्या प्रतिहतं चक्रमंशः स परमेष्ठिनः। तस्याभिषेक आरब्धो ब्राह्मणैर्ब्रह्मवादिभिः आभिषेचनिकान्यस्मै आजहरुः सर्वतो जनाः। सरित्समुद्रा गिरयो नागा गावः खगा मृगाः द्यौः क्षितिः सर्वभूतानि समाजहरुरुपायनम्। सोऽभिषिक्तो महाराजः सुवासः साध्वलङ्कृतः पत्न्यार्चिषालङ्कृतया विरेजेऽग्निरिवापरः। तस्मै जहार धनदो हैमं वीरवरासनं वरुणः सलिलस्रावमातपत्रं शशिप्रभं वायुश्च वालव्यजने धर्मः कीर्तिमयीं सृजम्। इन्द्रः किरीटमुत्कृष्टं दण्डं संयमनं यमः ब्रह्मा ब्रह्ममयं वर्म भारतीहारमुत्तमम्। हरिः सुदर्शनं चक्रं तत्पत्न्यव्याहतां श्रियं दशचन्द्रमसिं रुद्रः शतचन्द्रं तथाम्बिका सोमोऽमृतमया नश्वांस्त्वष्टा रूपाश्रयं रथम् अग्निराजगवं चापं सूर्यो रश्मिमया निशून् भूः पादुके योगमय्यौ द्यौः पुष्पावलिमन्वहम्। नाट्यं सुगीतं वादित्रमन्तर्धानं च खेचराः ऋषयश्चाशिषः सत्याः समुद्रः शङ्खमात्मजं सिन्धवः पर्वता नद्यो रथवीथिर्महात्मनः। सूतोऽथ मागधो वन्दी तं स्तोतुमुपतस्थिरे स्तावकांस्तानभिप्रेत्य पृथुर्वैन्यः प्रतापवान् मेघनिर्रादया वाचा प्रहसन्निदमब्रवीत्। पृथुरुवाच भोः सूत हेमागधसौम्यवन्दिल्लोकेऽधुना स्पष्टगुणस्य मे स्यात् किमाश्रयो मेस्तव एष योज्यतां मामय्य भुवन्वि तथा गिरो वः। तस्मात् परोक्षे स्मदुपश्रुतान्यलं करिष्यथ स्तोत्रमपीच्य वाचः। सत्युत्तमश्लोकगुणानुवादे जुगुप्सितं नस्तवयन्ति सभ्याः महद्गुणानात्मनि कर्तुमीशः कस्तावकैस्तावयते सतोऽपि तेस्या भविष्यन्निति विप्रलब्धो जनावहासं कुमतिर्न वेद। प्रभवो ह्यात्मनः स्तोत्रं जुगुप्सन्त्यपि विश्रुताः ह्रीमन्तः परमोदाराः पौरुषं वा विगर्हितं वयं त्वविदिता लोके सूताद्यापि वरीमभिः कर्मभिः कथमात्मानं गापयिष्याम बालवत्। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे पृथुचरिते पंचदशोऽध्यायः।